श्रीगणेशाय नमः। अथ श्री शनि वज्र पंजर कवचम्। ओम अस्य श्री शनैश्चर वज्र पंजर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः। श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे पाठे विनियोगः। ध्यानम् नीलाम्बरो नीलवपुः किरीटी गिद्धस्थितस्त्रास करो धनुष्मान्। चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद् वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वा मृषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य सौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करो पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पातु शितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरो ममान्तकः पातु यमो जानुयुगं तथा। पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इति एतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययश्जन्म द्वितीयस्तु मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इति एतत् कवचं दिव्यं सौरैर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान् नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। श्रीगणेशाय नमः। अथ श्री व्यासकृतं पितृस्तोत्रम्। जाबालिरुवाच गुरून् वद महाभाग वेदव्यास जगद्गुरो। गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः। श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा। पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृतः। पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरे प्रीतिमापन्ने प्रियन्ते सर्वदेवतः। पिता यस्य क्वचित् दुष्टो न तस्य कश्चिद् गतिः। जपोदानं तपोहोमः स्नानं तीर्थक्रियाविधिः। वृथैव तस्य सर्वाणि कर्माण्यानि कानिचित्। करोति सर्वदेवेशं पितरं चानुतप्ययः। अनुत्तापः पितुस्तीव्रं
विषं दहति यं सुतं जपादे विफलं तत्र दग्धचित्युक्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसेदते यत्नातो पितरं यस्तु कियत्पुण्यं च कारयेत् सतत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयम् शृणु वक्ष्ये पितुः स्तोत्रम् विष्णवे ब्रह्मणोदितं नाभे पद्मोद्भवोद्येन तुष्टाव पितरं सतम् ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्टिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादे यस्य दर्शनं महागुरुश्च गुरुवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतातिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हते तदोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत् स्वधा स्वधा स्वधेत्येवं यदेवारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेच्छादशतानां च पुण्यमेव न संशयः स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितं पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्रिदेवे च श्राद्धादीनां फलप्रदा बहिर्गच्छ मनमनस्सः पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे नित्या त्वं नित्यस्वरूपासि गुणरूपासि सुव्रते आविर्भावस्थिरो भावः सृष्टौ च प्रलये तव ॐ स्वस्तिश्च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षड्प्रशस्ताश्च कर्मिणां पुरासीस्त्वं स्वधा गोपी गोलोके राधिका सखे धृतो रसे स्वधात्मानं कृतं तेन स्वधा स्मृता इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदे तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः तदा पितृभ्यः प्रददौ तामेव कमलाननां
तां सम्प्राप्ययुस्ते च पितरश्च प्रहर्षिताः। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। श्रीगणेशाय नमः। अथ श्री पितृगीतम्। मार्कण्डेय उवाच अपि धन्यः कुले जाया दशमाकं मतिमान् नरः अकुर्वन् वित्तसाढ्यं यः पिण्डान्नो निर्वपेष्यते। रत्नवस्त्रमहायानं सर्वतो यादिकं वसो विभवे सति विप्रेभ्यः अस्मान्नुद्दिश्य दास्यते। अन्येन वान्यथा शक्त्या कालेऽस्मिन् भक्तिनम्रधे भोजिष्यते विप्राज्ञास्तन्मात्र विभवो नरः। असमर्थोन्नदानस्य वन्यशाकं स्वशक्तितः प्रदास्यते द्विजाग्रेभ्यः स्वल्पां यो वापि दक्षिणाम्। तत्राप्यसामर्थ्ययुतः करैर्गृहासे तांस्तिलान् प्रणम्य द्विजमुख्याय कस्मैचिदपि दास्यते। तिलः सप्ताष्टभिर्वापि समवेतं जलाञ्जलिं भक्तिनम्रः समुद्दिश्य योऽस्माकं सम्प्रदास्यते। यतः कुतश्चित् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे प्रीणयेत्तस्मात् भक्त्या युक्तः प्रदास्यते। सर्वाभावे वनं गत्वा कक्षमूलप्रदर्शकः सूर्यादिलोकपालानामिदमुच्यः पठिष्यते। न मेऽस्ति वित्तं न धनं न चान्यच्छाद्रस्य योग्यं स्वपितॄन्नतोऽस्मि। तृप्यन्तु भक्त्या पितरो मयेतो भुजो ततो वर्तमनि मारुतस्य। इत्येवं पितृभिर्गीतं भावाभावप्रयोजनं कृतं तेन भवेच्छाद्दं य एवं कुरुते द्विजः। ध्यानं नीलाम्बरो नीलवपुः किरीटी गिद्धस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करो पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु शितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा। पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इति एतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रेतो भवति सूर्यजः। व्ययस्जन्मद्वितीयस्तु मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रेतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इति एतत् कवचं दिव्यं सौरैर्यन्निर्मितं पुरा
द्वादशाष्टमजन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। श्रीगणेशाय नमः। अथ श्री व्यासकृतं पितृस्तोत्रम्। जाबालिरुवाच गुरून् वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृतः। पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरे प्रीतिमापन्ने प्रियन्ते सर्वदेवतः। पिता यस्य क्वचित् दुष्टो न तस्य कश्चिद् गतिः। जपोदानं तपोहोमः स्नानं तीर्थक्रियाविधिः। वृथैव तस्य सर्वाणि कर्माण्यानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्ययः। अनुत्तापः पितुस्तीव्रं विषं दहति यं सुतं। जपादि विफलं तत्र दग्धचित्युक्तबीजवत्। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसेदते। यत्नातु पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयम्। शृणु वक्ष्ये पितुः स्तोत्रम् विष्णवे ब्रह्मणोदितं। नाभे पद्मोद्भवोद्येन तुष्टाव पितरं सतम्। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्टिने सर्वतीर्थावलोकाय करुणासागराय च नमः। सदासुतोषाय शिवरूपाय ते नमः। सदापराधक्षमिणे सुखाय सुखदाय च। दुर्लभं मानुषमिदं येन लब्धं मया वपुः। संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नानतपोहोम जपादे यस्य दर्शनं महागुरुश्च गुरवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हते तथोच्चारणमात्रेण
तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत् स्वधा स्वधा स्वधेत्येवं यदेवारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेच्छादशतानां च पुण्यमेव न संशयः स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्विताम् पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्रिदेवे च श्राद्धादीनां फलप्रदा बहिर्गच्छ मनमनस्सः पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे नित्या त्वं नित्यस्वरूपासि गुणरूपासि सुव्रते आविर्भावस्थिरो भावः सृष्टौ च प्रलये तव ॐ स्वस्तिश्च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षड्प्रशस्ताश्च कर्मिणां पुरासीस्त्वं स्वधा गोपी गोलोके राधिका सखे धृतो रसे स्वधात्मानं कृतं तेन स्वधा स्मृता इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदे तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य युस्ते च पितरश्च प्रहर्षितः स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत् श्रीगणेशाय नमः अथ श्री पितृगीतं मार्कण्डेय उवाच अपि धन्यः कुले जाया दशमाकं मतिमान् नरः अकुर्वन् वित्तसाढ्यं यः पिण्डान्नो निर्वपेष्यते रत्नवस्त्रमहायानं सर्वतो यादिकं वसो विभवे सति विप्रेभ्यः अस्मान्नुद्दिश्य दास्यते अन्येन वान्यथा शक्त्या कालेऽस्मिन् भक्तिनम्रधे भोजिष्यते विप्राज्ञास्तन्मात्र विभवो नरः असमर्थोन्नदानस्य वन्यशाकं स्वशक्तितः प्रदास्यते द्विजाग्रेभ्यः स्वल्पां यो वापि दक्षिणां तत्राप्यसामर्थ्ययुतः करे गृहासे तांस्तिलान् प्रणम्य द्विजमुख्याय कस्मैचिदपि दास्यते तिलः सप्ताष्टभिर्वापि समवेतं जलाञ्जलिं भक्तिनम्रः समुद्दिश्य योऽस्माकं सम्प्रदास्यते यतः कुतश्चित् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे प्रीणयेत्तस्मात् भक्त्या युक्तः प्रदास्यते सर्वाभावे वनं गत्वा कक्षमूलप्रदर्शकः सूर्यादिलोकपालानामिदमुच्यः पठिष्यते न मेऽस्ति वित्तं न धनं न चान्यच्छाद्रस्य योग्यं स्वपितॄन्नतोऽस्मि तृप्यन्तु भक्त्या पितरो मयेतो भुजो ततो वर्तमनि मारुतस्य इत्येवं पितृभिर्गीतं भावाभावप्रयोजनं कृतं तेन भवेच्छाद्दं य एवं कुरुते द्विजः ध्यानं नीलाम्बरो नीलवपुः किरीटी गिध्रस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्ना सदा मम स्याद्वरदः प्रशान्तः ब्रह्मा उवाच शृणुध्वा मृषयः सर्वे सनिपेडाहरं महत्
कवचं सनिराजस्य सौरेरिदमनुत्तमा कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करो पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु शितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इति एतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययश्जन्मद्वितीयस्तु मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इति एतत् कवचं दिव्यं सौरैर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः श्रीगणेशाय नमः। अथ श्री व्यासकृतं पितृस्तोत्रम् जाबालिरुवाच गुरून् वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृतः पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरे प्रीतिमापन्ने प्रियन्ते सर्वदेवतः पिता यस्य क्वचित् दुष्टो न तस्य कश्चिद् गतिः जपोदानं तपोहोमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्ययः अनुत्तापः पितुस्तीव्रं विषं दहति यं सुतं जपादि विफलं तत्र दग्धचित्युक्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसेदते यत्नातो पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयम् शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभे पद्मोद्भवो येन तुष्टाव पितरं सतम् ब्रह्मोवाच
ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्टिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदासुतोषाय शिवरूपाय ते नमः सदापराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादे यस्य दर्शनं महागुरुश्च गुरुवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौते पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माणि यथार्हते तदोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत् स्वधा स्वधा स्वधेत्येवं यदेवारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेच्छादशतानां च पुण्यमेव न संशयः स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितं पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्रिदेवे च श्राद्धादीनां फलप्रदा बहिर्गच्छ मनमनस्सः पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे नित्या त्वं नित्यस्वरूपासि गुणरूपासि सुव्रते आविर्भावस्थिरो भावः सृष्टौ च प्रलये तव ॐ स्वस्तिश्च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षड्प्रशस्ताश्च कर्मिणां पुरासीस्त्वं स्वधा गोपी गोलोके राधिका सखे धृतो रसे स्वधात्मानं कृतं तेन स्वधा स्मृता इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदे तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य युस्ते च पितरश्च प्रहर्षितः स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत् श्रीगणेशाय नमः अथ श्री पितृगीतं मार्कण्डेय उवाच अपि धन्यः कुले जाया दशमाकं मतिमान् नरः अकुर्वन् वित्तसाढ्यं यः पिण्डान्नो निर्वपेष्यते रत्नवस्त्रमहायानं सर्वतो यादिकं वसो विभवे सति विप्रेभ्य
अस्मान्नुद्दिश्य दास्यते। अन्येन वान्यथा शक्त्या कालेऽस्मिन् भक्तिनम्रधे भोजिष्यते विप्राज्ञास्तन्मात्र विभवो नरः। असमर्थोन्नदानस्य वन्यशाकं स्वशक्तितः प्रदास्यते द्विजाग्रेभ्यः स्वल्पां यो वापि दक्षिणाम्। तत्राप्यसामर्थ्ययुतः करैर्गृहासे तांस्तिलान् प्रणम्य द्विजमुख्याय कस्मैचिदपि दास्यते। तिलः सप्ताष्टभिर्वापि समवेतं जलाञ्जलिं भक्तिनम्रः समुद्दिश्य योऽस्माकं सम्प्रदास्यते। यतः कुतश्चित् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे पीणयेत्तस्मात् भक्त्या युक्तः प्रदास्यते। सर्वाभावे वनं गत्वा कक्षमूलप्रदर्शकः सूर्यादिलोकपालानामिदमुच्यः पठिष्यते। न मेऽस्ति वित्तं न धनं न चान्यच्छाद्रस्य योग्यं स्वपितॄन्नतोऽस्मि। तृप्यन्तु भक्त्या पितरो मयेतो भुजो ततो वर्तमनि मारुतस्य। इत्येवं पितृभिर्गीतं भावाभावप्रयोजनं कृतं तेन भवेच्छाद्दं य एवं कुरुते द्विजः। ध्यानं नीलाम्बरो नीलवपुः किरीटी गिद्धस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्ना सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करो पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु शितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा। पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इति एतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययस्जन्मद्वितीयस्तु मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इति एतत् कवचं दिव्यं सौरैर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान् नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। श्रीगणेशाय नमः। अथ श्री व्यासकृतं पितृस्तोत्रम्। जाबालिरुवाच गुरून् वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव
तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृतः पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरे प्रीतिमापन्ने प्रियन्ते सर्वदेवतः पिता यस्य क्वचित् दुष्टो न तस्य कश्चिद् गतिः जपोदानं तपोहोमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्ययः अनुत्तापः पितुस्तीव्रं विषं दहति यं सुतं जपादि विफलं तत्र दग्धचित्युक्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसेदते यत्नातो पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयम् शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभे पद्मोद्भवो येन तुष्टाव पितरं सतम् ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्टिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादे यस्य दर्शनं महागुरुश्च गुरुवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेध शतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माणि यथार्हते तदोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत् स्वधा स्वधा स्वधेत्येवं यदेवारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभेच्छाद् शतानां च पुण्यमेव न संशयः स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितं पितॄणां प्राणतुल्या त्वं
द्विजजीवनरूपिणी श्राद्धाधिष्ठात्रिदेवे च श्राद्धादीनां फलप्रदा बहिर्गच्छ मनमनस्सः पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे नित्या त्वं नित्यस्वरूपासि गुणरूपासि सुव्रते आविर्भावस्थिरो भावः सृष्टौ च प्रलये तव ॐ स्वस्तिश्च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षड्प्रशस्ताश्च कर्मिणां पुरासीस्त्वं स्वधा गोपी गोलोके राधिका सखे धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदे तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः तदा पितृभ्यः प्रददो तामेव कमलाननां तां सम्प्राप्ययुस्ते च पितरश्च प्रहर्षितः स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। श्रीगणेशाय नमः। अथ श्री पितृगीतं मार्कण्डेय उवाच अपि धन्यः कुले जाया दशमाकं मतिमान् नरः अकुर्वन् वित्तसाढ्यं यः पिण्डान्नो निर्वपेष्यते रत्नवस्त्रमहायानं सर्वतो यादिकं वसो विभवे सति विप्रेभ्यः अस्मान्नुद्दिश्य दास्यते अन्येन वान्यथा शक्त्या कालेऽस्मिन् भक्तिनम्रधे भोजिष्यते विप्राज्ञास्तन्मात्र विभवो नरः असमर्थोन्नदानस्य वन्यशाकं स्वशक्तितः प्रदास्यते द्विजाग्रेभ्यः स्वल्पां यो वापि दक्षिणां तत्राप्यसामर्थ्ययुतः करैर्गृहासे तांस्तिलान् प्रणम्य द्विजमुख्याय कस्मैचिदपि दास्यते तिलः सप्ताष्टभिर्वापि समवेतं जलाञ्जलिं भक्तिनम्रः समुद्दिश्य योऽस्माकं सम्प्रदास्यते यतः कुतश्चित् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे प्रीणयेत्तस्मात् भक्त्या युक्तः प्रदास्यते सर्वाभावे वनं गत्वा कक्षमूलप्रदर्शकः सूर्यादिलोकपालानामिदमुच्यः पठिष्यते न मेऽस्ति वित्तं न धनं न चान्यच्छाद्रस्य योग्यं स्वपितॄन्नतोऽस्मि तृप्यन्तु भक्त्या पितरो मयेतो भुजो ततो वर्तमनि मारुतस्य इत्येवं पितृभिर्गीतं भावाभावप्रयोजनं कृतं तेन भवेच्छाद्दं य एवं कुरुते द्विजः।